आशोचम इत्यादि विशेषवचनानुसारेण तदहः इत्यादि सामान्यवचनानां संकोच एव युक्तः। अतएव स्मृतिभास्करे नाभिच्छेदात्मकं त्यक्तद्रव्यस्य कूटकमध्येऽपि सकुल्यैः इतरैर्वा द्रव्यप्रतिगृहे न दोषः इत्येवं सिद्धान्तम्। तस्मात् नाभिच्छेदात् पूर्वमेव दानादिकं कर्तव्यम् इति सूचितम्। शब्दः श्रूयते भोः। हरि ओम्। स्मृतौ यदा नाभिनालं वर्तते तस्य कर्तनात् पूर्वं पुत्रस्य जातकर्म संस्कारः अनन्तरं पुनः आशोचं भवति इत्यादि विशेषवचनम् अनुसृत्य जाते कुमारे पितॄणाम् आमोदात् पुण्यं तदहः इति स्मृतिः वर्तते। तदहः तस्मिन् तद्दिनम् इत्यर्थः। प्राङ्नाभिवर्धनात् पुण्यं तदहः इत्येके इति गौतमस्य वचनं वर्तते। न दहः इति शब्दस्य संकोचः करणीयः। तस्मात् स्मृतिभास्करग्रन्थे एवमुक्तं नाभिनालच्छेदात् पूर्वं दानसङ्कल्पं विधाय प्रत्येकरूपेण यद्वस्तु तत्र निक्षिप्तं वर्तते आशोचमध्ये सगोत्राणाम् इतराणां तद्दानं करणीयम्। तर्हि तैः यदि स्वीक्रियते तर्हि द्रव्यप्रतिग्रह दोषः तेषां न भवति इति उक्तम्। तस्मात् पुत्रजन्मानन्तरं नाभिनालच्छेदात् पूर्वमेव दानादिकं करणीयम् इति तात्पर्यम्। अथ नामकरणकालः। इदानीं नामकरणप्रसङ्गः उच्यते। निरूप्यन्ते कालास्विस्पष्टं नामकर्मणि मनुः शङ्कः इत्यादि मुनयः पुनः विभिन्नप्रकारेण नामकरणस्य कालं स्पष्टम् अत्र वदन्ति। तत्र मनुः किं वदति? निरूप्यन्ते कालास्तु विस्पष्टं नामकर्मणि मनुशङ्कप्रभृतिभिः मुनिभिर्बहुधा स्मृताः। तत्र मनुः किं वदति? कालविषये मनुः एवं ब्रवीति। दशमदिने अथवा द्वादशदिने यदि तिथिः पुण्यकरा भवति, मुहूर्तमपि समीचीनं भवति, शुभनक्षत्रं भवति चेत् तत्र कारयेत् पिता कारयेत् इति कथं? पिता कुर्यात् इति कारयेत् इति कथम् इति चेत् स्वार्थिकशब्दः इति अस्माभिः मन्तव्यम्। निजन्तप्रयोगः यद्यपि क्रियते परन्तु स्वार्थे निजन्तप्रयोगः। एवं यदि क्रियते तर्हि पिता एव कुर्यात् इत्यर्थः अस्माकम् उपलभ्यते। पितैव नामादि कारयेत्। कारयेत् इत्यस्य अर्थः कः? कुर्यात् इत्येव अर्थः। एवञ्च कारयेत् निजन्तप्रयोगः वर्तते किल? भवतु नाम निजन्तप्रयोगः परन्तु स्वार्थे निजन्तस्य प्रयोगः कृतः, अतः कुर्यात् इत्येव अर्थः। शङ्कोऽपि कुलदेवता नक्षत्राभिसम्बन्धं पिता कुर्यात् अन्यो वा कुलदेवतः इति शङ्कमुनिः एवं वदते। कुलदेवता नक्षत्रदेवतानां नामानि तत्र वक्तव्यं भवति। तदानीं कुलस्य नाम अनन्तरं पुनः
अस्माकं कुलदेवता इति भवति कुलदेवतायाः सम्बद्धं नामधेयं करणीयं भवति एकं नाम इति एकं नामधेयं कुलदेवता सम्बद्धं भवेत् यतः तदानीं नामकरणप्रसङ्गे चत्वारि नामानि भवन्ति तत्र व्यवहारार्थं किञ्चित् नामधेयं भवति तत्स्वीकृत्य उत्तरत्र व्यवहारं कुर्वन्ति परन्तु नक्षत्रनामधेयं कुलनामधेयम् इत्यादिकं सर्वं भवति तत्सर्वं निक्षिप्यते अत एव उच्यते एवं कुलदेवता नामधेयं नक्षत्रनामधेयम् इत्यादि यद्वर्तते तत्पुनः पिता एव कुर्यात् अनन्तरं कुलदेवतायाः नक्षत्रदेवतायाः नामधेयं पुनः कश्चन वंशस्य ज्येष्ठाः गरिष्ठः यः भवति सोऽपि कुर्यात् इति अत्र उच्यते कुलदेवता नक्षत्रापि सम्बन्धं पिता कुर्यात् अन्यो वा कुलवृद्धः पिता कर्तुं शक्यते पिता न क्रियते चेत् कुलवृद्धोऽपि कर्तुं शक्यते यदि कुलवृद्धः अहमेव करिष्यामि इति आग्रहं करोति तर्हि तेन किं करणीयम् इदानीं कुलदेवतायाः नामधेयं भवान् करोतु अनन्तरं नक्षत्रनामधेयं भवान् करोतु इति कुलवृद्धं प्रति उक्त्वा व्यवहारनामधेयम् इति यद्वर्तते तत् पुनः पिता एव कुर्यात् इत्यर्थः व्यासः किं वदति व्यासस्तु द्वादशाहादि कालान् आहा च धर्मवित् द्वादशा हेतुदं प्राप्ते नामकर्म विधीयते एकादशे वा दशमे जन्मनोऽनन्तरेऽपि वा मासे वा शतरात्रे वा पूर्णे संवत्सरेऽपि वा इति वर्तते धर्मज्ञः व्यासः नामकरणस्य पुनः द्वादशे दिने इति कालान् उवाच तत्र द्वादशे दिने प्राप्ते नामकरणं करणीयम् एकादशे अहने पिता नाम कुर्यात् इति वर्तते किल अतः एकादशे अहनि अपि नामकरणं कर्तुं शक्यते अनन्तरं जन्मनः आरभ्य दशमदिनेपि नामकरणं कर्तुं शक्यते अथवा यदा पुत्रस्य उत्पत्तिर्भवति तदनन्तरं पुनः शतदिनानाम् अनन्तरमपि नामकरणं कर्तुं शक्यते अथवा पुत्रजननात् एकवर्षानन्तरमपि नामकरणं कर्तुं शक्यते इति धर्मज्ञः व्यासः बबाण एवम् अनेकामाच व्यासः अष्टादशदिनं चापि प्रशस्तं नामकर्मणि तथा भविष्यत् वदन्त्यन्ये मनीषिणः इति अथवा पुत्रजननानन्तरम् अष्टादशे दिनाङ्के नामकरणस्य प्रशस्तं कालः इत्युच्यते एतद्विषयं भविष्यत्पुराणे उक्तम् केचन ज्ञानिनः अष्टादशे दिने नामकरणं कुर्वन्ति नामकरणं कुर्यात् इति वदन्ति इति भविष्यत्पुराणे उक्तम् वराहसंहितायां किम् उक्तम् तत्र विशेषप्रतिपादितः द्वादशे षोडशा एव नामकर्म तु कारयेत् इति कारयेत्तु इति वर्तते तुकारः वर्तते अतः कुर्यात् इत्यर्थः इत्रापि कारयेत् इत्यस्य कुर्यात् इत्येव अर्थः स्वार्थे निजन्तप्रयोगः एवञ्च अत्र किमुच्यते वाराहसंहितायां नामकरणविषये अन्यः विशेषः अत्र प्रतिपादितः द्वादशे दिने अथवा षोडशे दिने नामकरणं कर्तुं शक्यते इति उक्तम् विशेषः इति ज्ञातव्यम् संहितावचनम् इत्येव विशेषः वाराहसंहितावचनं कारयेत्तु इति वर्तते कारयेत् इत्यस्य स्वार्थे निजन्तप्रयोगः इति मत्वा पुनः कुर्यादित्येव अर्थः अतः अन्येन कारयेत् इति नार्थः कुर्यादित्येव अर्थः पिता
द्वादशे दिने अथवा षोडशे दिने वारासंहितावचनस्य अयमर्थः इदं तात्पर्यम्। शङ्को विशेषम् अवदत् दशमे नामकर्मणि दशम्यां पूर्वस्नातः शिशुम् उत्थाप्य कारयेत्। उत्थाप्य नाम पूर्वशय्यातः इत्यर्थः। शङ्क इति स्मृतिकारः वदति दशमे दिने नामकरणं कर्तुं शक्यते इति विशेषम् उवाच। दशमे दिने नामकरणदिने पुत्रजन्मनः पुत्रजन्म समये यथा कर्ता मङ्गलस्नानं करोति तद्वदेव दशमे दिनेपि मङ्गलस्नानं कुर्ते। अर्थात् नामकरणदिनेपि मङ्गलस्नानं शुद्धस्नानं शुद्धिस्नानं कुर्यात्। अनन्तरं पुत्रं पूर्वशय्यायां शयितं पुत्रं स्वीकृत्य अन्यत्र शय्यायां पुत्रं स्थापयेत्। पितॄणाम् अभिवृद्ध्यर्थं नान्दीश्राद्धं च तदानीं कारयेत्। तदानीं नान्दीमुखपितॄन् सम्पूज्य अनन्तरं पिता पुत्रस्य नामकरणं कुर्यात् इति शङ्कमुनेः अयम् अभिप्रायः। हर्षः भवति इति दृष्ट्या पितृपूजा अपि तदानीं करणीया। इति सम्पूज्य च पितॄन् नाम कुर्यात् पिता तदा इति दशम्याम् एव कर्तुं शक्यते इति उवाच। अत एव पारस्करः इति कश्चन ऋषिः ब्राह्मणान् भोजयित्वा पिता नाम करोति इति। दशमे दिने प्रातरेव उत्थाय ब्राह्मणभोजनादिकं विधाय अनन्तरं पिता नामकरणं कुर्यात् इति पारस्करः वदति। दशम्यां नामकरणं न सर्वेषां मुनीनां पुनः दशम्यां नामकरणं सम्मतं न भवति इति उच्यते। भविष्यत्पुराणे उक्तं नामधेयं दशम्यां तु केचिदिच्छन्ति दशमे दिने नामधेयं केचित् इच्छन्ति तावदेव। अत्र व्यवस्था विज्ञेय स्वगृह्योदितमार्गतः गृह्यसूत्रे स्वकीयगृह्यसूत्रे यथा उक्तं तथा व्यवस्थां कुर्यात् इत्युच्यते एतस्मिन् विषये। अतः गर्गाचार्यः किं वदति नामकरणस्य प्रशस्तं नक्षत्रं वर्तते तन्नक्षत्रं स्वीकृत्य तदानीं पुनः नामधेयं नामकरणं करणीयम् इति गर्गस्त्वाः विशेषतः नक्षत्राणि प्रशस्तानि इति। अनन्तरम् उत्तरारेवती तानि नक्षत्राणि कानि इति चेत् उत्तरारेवती हस्तमूलपुष्याश्विवारुणा श्रवणादिति मैत्राणि स्वाति मृगशिरस्तथा प्राजापत्यं धनिष्ठा च प्रशस्ता नामकर्मणि प्रशस्ता स्थितिर्भवति। नक्षत्राणि कानि इति चेत् उत्तरा रेवती हस्तः मूलं पुष्यः अश्विनी वरुण अर्थात अश्विनी वरुण देवता का शतभिषा नक्षत्रम विष्णु देवता का श्रवण नक्षत्रम अदिति देवता का पुनर्वसु नक्षत्रम मित्र देवता का अनुराधा नक्षत्रम स्वाति नक्षत्रम मृगशिरा नक्षत्रम एवं प्रजापति देवता का रोहिणी नक्षत्रम धनिष्ठा नक्षत्रम एतत् सर्वं नामकरणस्य प्रशस्तं भवति इति उच्यते। एवं गुरुशुक्राणां यदा लग्नात् पंचमे स्थाने अथवा नवमस्थाने यदि गुरुशुक्रौ भवतः अर्थात् त्रिकोणमध्ये यदा गुरुशुक्रयोः स्थानं भवति अथवा
दृष्टिः यदा भवति तदानीं तत्र तृतीयस्थाने षट्स्थाने अथवा एकादशस्थाने पापग्रहाः यदि भवन्ति शुभदृष्टिः यदा भवति तदानीं तस्मिन् राशौ पूर्वाह्णे नामकरणं कुर्यात् अपराह्णे पुनः नामकरणं न करणीयम् मध्याह्ने मध्यरात्रौ नामकरणम् इति गर्गः नामकरणस्य प्रशस्तं कालम् उवाच ज्ञातं वा अतः नामकरणं पूर्वाह्ने नामकरणं करणीयं मध्याह्नेऽपि मास्तु अपराह्ने मास्तु रात्रौ मास्तु समये पुनः क्रमेण तत्तन्मास नामधेयं वक्तव्यं भवति पुत्रस्य कृते मया उक्तं किल पुत्रस्य कृते चत्वारि नामधेयानि कुर्वन्ति प्रथमतः किं कुर्वन्ति मासस्य नामधेयं किम् इति मासनामधेयं प्रथमतः तत्र इदानीं स्थापयन्ति कथम् उदाहरणत्वेन व्यासः वदति यथाक्रमम् अत्र व्यासः कृष्णोऽनन्तो अच्युतश्चक्री वैकुण्ठोऽथ जनार्दनः उपेन्द्रो यज्ञपुरुषो वासुदेवस्तथा हरिः क्रमात् इति इदानीं चैत्रमासः चैत्रवैशाख ज्येष्ठः आषाढः इति वर्तते चैत्रमासे यदि पुत्रोत्पत्तिर्भवति तदानीं शिशुनामधेयं किं भवति मासनामधेयं कृष्णः इति अनन्तरं वैशाखमासे वैकुण्ठः चैत्रवैशाख भाद्रपदमासे जनार्दनः आश्वयुजमासे उपेन्द्रः कार्तिकमासे यज्ञपुरुषः मार्गशिरमासे वासुदेवः पुष्ये हरिः माघे योगीशः फाल्गुणे पुण्डरीकाक्षः इति क्रमेण तत्तन्मासेषु जातानां पुत्राणां कृते तत्तन्मासनियामक भगवद्रूपाणि यानि सन्ति तेषां नामधेयं पुत्रस्य मासनामधेयरूपेण प्रथमतः मासनामधेयं दद्यात् इति कुर्यात् इत्यर्थः वर्णानां निजनामानि मनुराह यथाक्रमम् मङ्गल्यं ब्राह्मणस्य क्षत्रियस्य युक्तं शूद्रस्य दुर्गुप्सितम् इति मङ्गलबलधननिन्दा प्रतिपादकान्येव तेषां क्रमेण नामधेयानि भवन्ति इत्यर्थः एतदुच्यते मनुः किं वदति तत्तत् वर्णानुक्रमेण स्वाभाविकरूपेण नामधेयं भवति वर्णक्रमः एवं वर्तते यदि ब्राह्मणजातो कश्चन पुत्रः उत्पन्नः तदानीं बलसूचकानि नामधेयानि जातो पुनः संपत्सूचकानि नामधेयानि शूद्रजातो निन्दासूचकानि नामधेयानि भवन्ति अनेन क्रमेण नामकरणं करणीयम् इति मनोः अभिप्रायः मङ्गलं बलं धनं निन्दाप्रतिपादक नामधेयम् एवं चतुर्णां वर्णानां कृते एवं नामधेयं करणीयम् इत्यभिप्रायः नैव स्थापनीयम् इति वर्तते तत्कथं सङ्गच्छते ताडयन्ति किल तस्मान् यदि एवं क्रियते अस्माभिः इति प्रश्नः सन्देहः तदानीम् उच्यते नैव तथा कुतः क्रियते प्राक्तनैः इति चेत् तैः यत् पापं कृतं वर्तते अतः तस्य पापस्य परिहारार्थं तादृशं नामधेयं स्थापनीयम् इति ज्येष्ठाः वदन्ति अत एव निन्दाप्रतिपादकं नामधेयं तेषां कृते कुर्यात् इत्यर्थः
यमोऽपि अत्र नियमम् आह। यमः अस्मिन् विषये कञ्चित् नियमं वदति। ब्राह्मणस्य कृते कथं नामधेयं करणीयम् इति चेत् शर्मदेवश्च विप्रस्य वर्मत्राता च भूभुजः भूतिर्दत्तश्च वैश्यस्य दासः शूद्रस्य कारयेत् इति वर्तते। एवं वर्तते। मंगलादीन्येवं विधानि सम्पद्यन्ते भद्रशर्मा भद्रदेवः शक्तिपालः धनपुष्पः हीनदासः इत्यादि। यमः एतस्मिन् विषये नियमं वदति। ब्राह्मणस्य शर्म देव इत्यादि नामानि भवन्ति। क्षत्रियस्य वर्म त्राता इत्यादि नामधेयानि। वैश्यस्य ऐश्वर्यसम्बद्धं भूतिः दत्तः इति। तत्र पुराणेषु एतन्नामधेयं श्रूयते अस्माकम्। देवदत्त इत्यपि भवति वैश्यस्य कृते नामधेयं। चारुदत्तः चारुदत्तोऽपि वैश्यः चारुदत्तः इति भवति। शूद्रस्य पुनः दास इति नामधेयं दातव्यं कुर्यात् इति यमस्मृतिकाराणाम् अभिप्रायः। क्रमेण ब्राह्मणादीनां मङ्गलं बलम् इत्यादि आर्थिकं पदं पूर्वपदं भवेत्। इत्याद्यर्थसूचकं पदं पूर्वपदं भवेत्। तत्र शर्म वर्म इत्यादि पदानि उत्तरपदानि भवन्ति। एवं विचार्यमाणे वर्णक्रमानुसारेण प्रायः एवं नामधेयानि भवन्ति। कथं? ब्राह्मणस्य नामधेयं भद्रशर्मा। भद्र इति मङ्गलं सूचयति। भद्रशर्मा इति अथवा भद्रदेवः इति भवति। क्षत्रियस्य शक्तिपालः, वैश्यस्य धनपुष्पः, शूद्रस्य हीनदासः। अनेन क्रमेण नामधेयानि ज्ञातव्यानि अस्माभिः इति उक्तम्। अनन्तरं बैजावापो विशेषं मुनिः। बैजावापः इति कश्चन मुनिः वर्तते। सः एवं विशेषं वदति। यदा पिता नामकरणं अक्षरद्वयस्य नामधेयं त्र्यक्षरात्मकम् अथवा चतुः पंच षट् सप्त इत्यादि संख्यायुक्तं नामधेयं पिता पुत्रस्य कृते दातव्यम् इति घोषराणि भवेयुः। अनन्तरं मध्ये पुनः अन्तस्थाक्षराणि भवेयुः। दीर्घाक्षराणि पुनः अन्ते भवेत्। अपि च अन्ते अभिनिष्टान अर्थात् विसर्गः भवेत् इति बैजावापमुनीनाम् अयम् अभिप्रायः। पिता नाम करोत्येकाक्षरं द्व्यक्षरं त्र्यक्षरं चतुरक्षरम् अपरिमितं वा घोषवदादि अन्तरस्थम् अन्तस्थम् दीर्घाभिनिष्ठानान्तम् इति कृदन्तं कुर्यान्न तद्दिदान्तम् इति। कृदन्तनामधेयं भवेत्, तद्दिदान्तनामधेयं न भवेत् इति। कृदन्तनामधेयं नाम धातूनां कृत्प्रत्यये कृते नामधेयम् उपलभ्यते। कृदन्त इति वर्तते। नतः नन्दितः इत्यादि कृदन्त प्रत्ययान्त शब्दाः। तद्दिदान्त नामधेयं नाम किम् इति चेत् दाशरथिः कार्ष्णिः इत्यादि तद्दिदान्त शब्दाः इत्युच्यन्ते। तथा नामधेयं न भवेत् इति उच्यते। एतावत्पर्यन्तं बैजावापमुनीनाम् अभिप्रायः कः इति अस्माभिरुक्तम्। नाम्नः आदौ एव भवेत्। वर्गस्य तृतीय चतुर्थ अक्षराणि घोषाक्षराणि इति वदन्ति। उदाहरणार्थं ग घ ड ढ ज झ इत्यादीनि अक्षराणि घोषाक्षराणि भवन्ति।
ಅಂತಸ್ಥಾಕ್ಷರಾಣಿ ಕಾನಿ ಯರಳವ ಎರಳವ ಅಂತಸ್ಥ इति पाणिनिना उक्तम् अतः तानि अक्षराणि अन्तस्थानि येनः नाम नामधेयस्य मध्यको अभिनिष्टानं नाम किम् अभिनिष्टानं नाम विसर्गः इत्यर्थः तत्पुनः अन्ते भवेत् इत्युच्यते अथवा पिता पितामहादिसिद्धं नाम कुर्यात् यदाह शङ्कः कुलदेवता नक्षत्रापिदं बन्धं पिता नाम कुर्यात् अन्यो वा कुलवृद्ध इति अथवा एवमुच्यते पिता पिता किं करोति पितामहस्य यन्नाम वर्तते तदेव नामधेयं पुनः पुत्रस्य करोति इमं विषयं शङ्कमुनिः उक्तवान् कुलदेवता अथवा नक्षत्रसम्बद्धं नामधेयं पिता कुर्यात् अथवा कुलस्य वृद्धः यः वदति कुर्यात् इति वदति स्त्रीणां पुनः नामधेयं मनुः एवं वदति स्त्रीणां सुकोद्यमक्रूरं विस्पष्टार्थं मनोहरं मङ्गल्यं दीर्घवर्णान्तम् आशीर्वादाभिधानवत् इति मनुः अध्याय द्वितीयाध्याये श्लोकत्रयस्त्रिंशत् श्लोके उक्तवान् सुकोद्यम नाम किम् उद्यम नाम वक्तुं योग्यं सुलभेन वक्तुं योग्यं सुकोच्चारण योग्यम् इत्यर्थः मङ्गल्यं नाम मङ्गलवाची इत्यर्थः दीर्घवर्णः आकारः ईकारो वा अतएव पारस्करः वदति अयुगक्षरमाकारान्तं स्त्रियः इति शङ्कोऽपि ईकारान्तं स्त्रीणाम् एवं कृते नाम्नि शुचि तत्कुलं भवति इति वदति उवाच स्त्रीणां सुखेन यद्वक्तुं शक्यते सुखकर उच्चारण योग्यं नामधेयं मृदुनामधेयं स्पष्टार्थं नामधेयं मनोहरं मङ्गलकरं दीर्घवर्णयुक्तम् आशीर्वादसूचकं नामधेयं स्त्रीणां कृते कुर्यात् इति वदति सुकोद्यम नाम किं सुखेन उच्चरितुं योग्यम् इत्यर्थः मङ्गल्यं नाम किं मङ्गलवाचकम् इत्यर्थः दीर्घवर्णः इत्यस्य अर्थः कः आकारः अथवा ईकारः अन्ते भवेत् कथम् उदाहरणं किम् इति चेत् यशोदा इति भवति शान्ता सुषमा मनोरमा वसुधा अलकनन्दा मन्दाकिनी इति ईकारान्तशब्दः इत्यादि भवेयुः नामकरण प्रसंगे एतत् सर्वं भवेत् अतएव तस्मादेव पारस्करः विषमसंख्याक्षराणि अर्थात् तृतीयाक्षरं पंचमाक्षरं आकारान्त अक्षरं वक्तव्यम् इति स्त्रीणां कृते वक्तव्यं कुर्यात् इति पारस्करोऽपि उवाच शङ्कमुनिरपि स्त्रीणां कृते ईकारान्त शब्दः भवेत् इति वदति एवं क्रियते चेत् फलं किम् इति चेत् यद्येवं क्रियते तर्हि अस्मत्कुलं पवित्रं भवति इति दृष्ट्या एवं नामकरणं करणीयम् इति वदति एवञ्च जातकर्म नामकरणकालादिनिरूपणम् इदानीं समाप्तम् हरये नमः प्रणाम आचार्य एकादशी अहनि पिता नाम कुर्यात् इति कुत्रापि नोक्तं किल गुरुः नास्ति आचार्य कुत्रापि अस्माभिः सर्वत्र एकादशे अहनि पिता नाम कुर्यात् इति श्रुतिवचनं वर्तते इति सर्वदा उच्यते परन्तु तत् न श्रूयते आचार्य अत्र अस्ति व्यासः द्वादशाहे तु सम्प्राप्ते परन्तु एतद् वाक्यं न दृश्यते इत्येव एकादशे वा दशमे जन्मनो अनन्तरेऽपि वा इति उक्तम्
परन्तु तद्वाक्यं न श्रूयते अत्र तद्वाक्यस्य उल्लेखमेव नास्ति अत्यन्तम् आश्चर्यम्। आचार्य प्रश्नः अस्ति कर्तुं शक्यते वा? हरि ओम्। आचार्य प्रश्नः कर्तुं शक्यते? कर्तुं शक्यते, शीघ्रं वदतु। आचार्य ह्यः यत् लिखित्वा दत्तं यत् रात्रिजलं पुनः प्रातःकाले प्रातुं शक्यते वा? हाँ हाँ हाँ, यदि जलं नोपलभ्यते कुतः तत् उक्तं प्रातःकाले उत्थाय नदीं प्रति गन्तुं न शक्यते यदि दुष्टमृगाः अपि च कदाचित् हानिः तदानीं भवेत्। अतः प्रातरेव जलसङ्ग्रहं विधाय जलेनैव स्नातुं शक्यते इति लिखितं तत्। इत्युक्ते आचार्य पेयजलरूपेण अग्रिमदिवसे उपयोगं भवितुं शक्नोति वा? शक्नोति भोः, अस्मिन् काले सर्वं शक्नोति। यतः नगरेषु मध्ये जलमेव नागच्छति किल। न इत्युक्ते अस्माकं ग्रामे कूपः वर्तते तर्हि, किन्तु